श्री गणपत्यथर्वशीर्ष। ओम भद्रं कर्णेभिः शृणुयाम देवा, भद्रं पश्येमाक्षभिर्यजत्राः, स्थिरंगे तुष्टुवासस्तनुभिः, वयसेम देवहितं यदायुः। ओम स्वस्ति न इंद्रो वृद्धस्रवाः, स्वस्ति नः पूषा विश्ववेदाः, स्वस्ति न ताक्ष्यो अरिष्टनेमिः, स्वस्ति नो बृहस्पतिर्दधातु। ओम तन्मामवतु तद्वक्तारमवतु, अवतु माम् अवतु वक्तारम्। हरिः ओम। नमस्ते गणपतये, त्वमेव प्रत्यक्षं तत्त्वमसि, त्वमेव केवलं कर्तासि, त्वमेव केवलं धर्तासि, त्वमेव केवलं हर्तासि, त्वमेव सर्वं खल्विदं ब्रह्मासि, त्वं साक्षादात्मसि नित्यं। ऋतं वच्मि सत्यं वच्मि, त्वं माम् अवक्तारम् अवश्रोतारम् अवदातारम् अवधातारम्, अवानुचानमवशिष्यम् पश्चातात् पुरस्तात् अवुत्तरातात् अवदक्षिणातात् अवचोर्ध्वरातात् अवधरातात् अवाधरातात्, सर्वतो मां पाहि पाहि समन्तात्। त्वं वाङ्मयस्त्वं चिन्मयः, त्वमानन्दमयस्त्वं ब्रह्ममयः, त्वं सच्चिदानन्दादितीयोऽसि, त्वं प्रत्यक्षं ब्रह्मासि, त्वं ज्ञानमयो विज्ञानमयोऽसि। सर्वं जगदिदं तत्त्वो जायते, सर्वं जगदिदं तत्त्वस्तिष्ठति, सर्वं जगदिदं त्वयि लयमेष्यति, सर्वं जगदिदं त्वयि प्रत्येति। त्वं भूमिरापो नलो नीलो नभः, त्वं चत्वारि वाक्यपदानि, त्वं गुणत्रयातीतः, त्वमस्थात्रयातीतः, त्वं देहत्रयातीतः, त्वं कालत्रयातीतः, त्वं मूलाधारस्थितोऽसि नित्यं, त्वं शक्तित्रयात्मकः, त्वां योगिनो ध्यायन्ति नित्यं। त्वं ब्रह्मा त्वं विष्णुस्त्वं रुद्रस्त्वं इन्द्रस्त्वं अग्निस्त्वं वायुस्त्वं सूर्यस्त्वं चन्द्रमास्त्वं, ब्रह्म भूर्भुवः स्वरोऽहं। गणादिं पूर्यमुच्चार्य वर्णादिं तदन्तरम्, अनुस्वारः परतरः अर्धेन्दुलसितं तारेण रिद्धम्। एतत्त्वमनुस्वरूपं गकारः पूर्वरूपम्, अकारो मध्यमरूपम्, अनुस्वार चान्त्यरूपम्, बिन्दुरुत्तररूपम्, नादः सन्धानं सहिता सन्धिः, शेषा गणेश विद्या गणकृषिः, निश्ची गायत्रीच्छन्दः गणपतिर्देवता। ओम गं गणपते नमः। एकदन्ताय विद्महे वक्रतुण्डाय धीमहि, तन्नो दन्ती प्रचोदयात्। एकदन्तं चतुर्हस्तं पाशं कुशधारिणं, रदं च वरदं हस्तैर्बिभ्राणं मूषकध्वजं, रक्तं लम्बोदरं शूर्पकर्णकं रक्तवाससं, रक्तगन्धानुलिप्ताङ्गं रक्तपुष्पैः सुपूजितं, भक्तानुकम्पिनं देवं जगत्कारणमच्युतम्। आविर्भूतं च सृष्ट्यादौ प्रकृतेः पुरुषात् परम्, एवं ध्यायति यो नित्यं स योगी योगिनां वरः। नमो व्रातपतये नमो गणपतये, नमः प्रथमपतये, नमस्तेस्तु लम्बोदराय एकदन्ताय, विघ्ननाशिने शिवसुताय, श्रीवरदमूर्तये नमो नमः। एतत् अथर्वशीर्षं योधिते स ब्रह्म भूयाय कल्पते, स सर्वतः सुखमेधते, स सर्वविघ्नैर्बाध्यते, स पञ्चमहापापात् प्रमुच्यते। सायं धियानो दिवसकृतं पापं नाश्यति, प्रातर्धियानो रात्रिकृतं पापं नाश्यति, सायं प्रातः प्रायुङ्जानो अपापो भवति, सर्वत्राधियानो विघ्नो भवति, धर्मार्थकाममोक्षं च विन्द्यति। इदम् अथर्वशीर्षं शिष्याय न देयं, यो यदि मोहात् दास्यति स पापीयान भवति। सहस्रावृतनाथ यं यं काममधीते, तब तमनेन साध्येत। अनेन गणपति भीष्यन्ति न वाग्मी भवति, चतुर्थयामन प्रसञ्जपति स विद्यावान भवति, स यशोवान भवति। इत्यर्थवर्णवाक्यं ब्रह्माद्यावरणं विद्यात् न विभेति कदाचनेति। यो दुर्वां कुरैर्यजति
स वैश्वणोपमो भवति। यो लार्जयति स यशोवान् भवति। स मेधावान् भवति। यो मोदकसहस्रेण यजति स वाञ्छितफलमवाप्नोति। यः साज्यस्मृतिर्यजति स सर्वं लभते स सर्वं लभते। अष्टो ब्राह्मणान् सम्यक् ग्रहयित्वा सूर्यवर्चस्वी भवति। सूर्यग्रहे महानद्यां प्रतिमा सन्निधो वाजपत्वा सिद्धमन्त्रो भवति। महाविघ्नात् प्रमुच्यते महादोषात् प्रमुच्यते महापापात् प्रमुच्यते। स सर्वविद्वति स सर्वविद्वति य एवं वेद इत्युपनिषद्। हरिः ओम्। नमस्ते गणपतये। त्वमेव प्रत्यक्षं तत्त्वमसि। त्वमेव केवलं कर्तासि। त्वमेव केवलं धर्तासि। त्वमेव केवलं हर्तासि। त्वमेव सर्वं खल्विदं ब्रह्मासि। त्वं साक्षादात्मसि नित्यम्। ऋतं वच्मि सत्यं वच्मि। त्वं माम् अवक्तारम् अवश्रोतारम् अवदातारम् अवधातारम् अवानुचानमवशिष्यम् अवपश्चातात् अवपुरस्तात् अवुत्तरातात् अवदक्षिणातात् अवचोर्ध्वरातात् अवधरातात् अवाधरातात् सर्वतो मां पाहि पाहि समन्तात्। त्वं वाङ्मयस्त्वं चिन्मयः त्वमानन्दमयस्त्वं ब्रह्ममयः। त्वं सच्चिदानन्दादितीयोऽसि। त्वं प्रत्यक्षं ब्रह्मासि। त्वं ज्ञानमयो विज्ञानमयोऽसि। सर्वं जगदिदं तत्त्वो जायते सर्वं जगदिदं तत्त्वस्तिष्ठति। सर्वं जगदिदं त्वयि लयमेष्यति। सर्वं जगदिदं त्वयि प्रत्येति। त्वं भूमिरापो नलो नीलो नभः। त्वं चत्वारि वाक्यपदानि। त्वं गुणत्रयातीतः त्वमस्थात्रयातीतः। त्वं देहत्रयातीतः त्वं कालत्रयातीतः। त्वं मूलाधारस्थितोऽसि नित्यम्। त्वं शक्तित्रयात्मकः। त्वां योगिनो ध्यायन्ति नित्यम्। त्वं ब्रह्मा त्वं विष्णुस्त्वं रुद्रस्त्वं इन्द्रस्त्वं अग्निस्त्वं वायुस्त्वं सूर्यस्त्वं चन्द्रमास्त्वं ब्रह्म भूर्भुवः स्वरोऽहम्। गणादिं पूर्यमुच्चार्य वर्णादिं तदन्तरम् अनुस्वारः परतरः अर्धेन्दुलसितं तारेण रिद्धम्। एतत्त्वमनुस्वरूपम्। गकारः पूर्वरूपम् अकारो मध्यमरूपम् अनुस्वारचान्त्यरूपम् बिन्दुरुत्तररूपम्। नादः सन्धानं सहिता सन्धिः शेषा गणेश विद्या गणकृषिः निश्ची गायत्रीच्छन्दः गणपतिर्देवता। ॐ गं गणपते नमः। एकदन्ताय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्ती प्रचोदयात्। एकदन्तं चतुर्हस्तं पाशं कुशधारिणं रदं च वरदं हस्तैर् बिभ्राणं मूषकध्वजं रक्तं लम्बोदरं शूर्पकर्णकं रक्तवाससं रक्तगन्धानुलिप्ताङ्गं रक्तपुष्पैः सुपूजितं भक्तानुकम्पिनं देवं जगत्कारणमच्युतम् आविर्भूतं च सृष्ट्यादौ प्रकृतेः पुरुषात् परम् एवं ध्यायति यो नित्यं स योगी योगिनां वरः। नमो व्रातपतये नमो गणपतये नमः प्रथम पतये नमस्तेस्तु लंबोदराय एकदन्ताय विघ्ननाशिने शिवसुताय श्रीवरदमूर्तये नमो नमः। एतत् अथर्वशीर्षं योधिते स ब्रह्म भूयाय कल्पते स सर्वतः सुखमेधते स सर्वविघ्नैर्बाध्यते स पञ्चमहापापात् प्रमुच्यते। सायं धियानो दिवसकृतं पापं नाश्यति प्रातर्धियानो रात्रिकृतं पापं नाश्यति। सायं प्रातः प्रायुङ्जानो अपापो भवति सर्वत्राधियानो विघ्नो भवति। धर्मार्थकाममोक्षं च विन्दति। इदम् अथर्वशीर्षं शिष्याय न देयम् यो यदि मोहात् दास्यति स पापीयान् भवति। सहस्रावृतनात् यं यं काममधीते तव तमनेन साध्येत्। अनेन गणपति भीष्यन्ति न वाग्मी भवति। चतुर्थयामन् प्रसञ्जपति स विद्यावान् भवति स यशोवान् भवति। इत्यर्थवर्णवाक्यं ब्रह्माद्यावरणं विद्यात् न विभेति कदाचनेति।
यो दुर्वां कुरैर्यजति स वैश्वणोपमो भवति। यो लार्जयति स यशोवान् भवति। स मेधावान् भवति। यो मोदकसहस्रेण यजति स वाञ्छितफलमवाप्नोति। यः साज्यस्मृतिर्यजति स सर्वं लभते स सर्वं लभते। अष्टो ब्राह्मणान् सम्यक् ग्रहयित्वा सूर्यवर्चस्वी भवति। सूर्यग्रहे महानद्यां प्रतिमा सन्निधो वाजपत्वा सिद्धमन्त्रो भवति। महाविघ्नात् प्रमुच्यते महादोषात् प्रमुच्यते महापापात् प्रमुच्यते। स सर्वविद्वति स सर्वविद्वति य एवं वेद इत्युपनिषद्। हरिः ओम्। नमस्ते गणपतये। त्वमेव प्रत्यक्षं तत्त्वमसि। त्वमेव केवलं कर्तासि। त्वमेव केवलं धर्तासि। त्वमेव केवलं हर्तासि। त्वमेव सर्वं खल्विदं ब्रह्मासि। त्वं साक्षादात्मसि नित्यम्। ऋतं वच्मि सत्यं वच्मि। त्वं माम् अवक्तारम् अवश्रोतारम् अवदातारम् अवधातारम् अवानुचानमवशिष्यम् अवपश्चातात् अवपुरस्तात् अवुत्तरातात् अवदक्षिणातात् अवचोर्ध्वरातात् अवधरातात् अवाधरातात् सर्वतो मां पाहि पाहि समन्तात्। त्वं वाङ्मयस्त्वं चिन्मयः त्वमानन्दमयस्त्वं ब्रह्ममयः। त्वं सच्चिदानन्दादितीयोऽसि। त्वं प्रत्यक्षं ब्रह्मासि। त्वं ज्ञानमयो विज्ञानमयोऽसि। सर्वं जगदिदं तत्त्वो जायते सर्वं जगदिदं तत्त्वस्तिष्ठति। सर्वं जगदिदं त्वयि लयमेष्यति। सर्वं जगदिदं त्वयि प्रत्येति। त्वं भूमिरापो नलो नीलो नभः। त्वं चत्वारि वाक्यपदानि। त्वं गुणत्रयातीतः त्वमस्थात्रयातीतः। त्वं देहत्रयातीतः त्वं कालत्रयातीतः। त्वं मूलाधारस्थितोऽसि नित्यम्। त्वं शक्तित्रयात्मकः। त्वां योगिनो ध्यायन्ति नित्यम्। त्वं ब्रह्मा त्वं विष्णुस्त्वं रुद्रस्त्वं इन्द्रस्त्वं अग्निस्त्वं वायुस्त्वं सूर्यस्त्वं चन्द्रमास्त्वं ब्रह्म भूर्भुवः स्वरोऽहम्। गणादिं पूर्यमुच्चार्य वर्णादिं तदन्तरम् अनुस्वारः परतरः अर्धेन्दुलसितं तारेण रिद्धम्। एतत्त्वमनुस्वरूपम् गकारः पूर्वरूपम् अकारो मध्यमरूपम् अनुस्वार चान्त्यरूपम् बिन्दुरुत्तररूपम् नादः सन्धानम् सहिता सन्धिः शेषा गणेश विद्या गणकृषिः निश्ची गायत्रीच्छन्दः गणपतिर्देवता। ॐ गं गणपते नमः। एकदन्ताय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्ती प्रचोदयात्। एकदन्तं चतुर्हस्तं पाशं कुशधारिणं रदं च वरदं हस्तैर् बिभ्राणं मूषकध्वजं रक्तं लम्बोदरं शूर्पकर्णकं रक्तवाससं रक्तगन्धानुलिप्ताङ्गं रक्तपुष्पैः सुपूजितं भक्तानुकम्पिनं देवं जगत्कारणमच्युतम् आविर्भूतं च सृष्ट्यादौ प्रकृतेः पुरुषात् परम् एवं ध्यायति यो नित्यं स योगी योगिनां वरः। नमो व्रातपतये नमो गणपतये नमः प्रथमपतये नमस्तेस्तु लम्बोदराय एकदन्ताय विघ्ननाशिने शिवसुताय श्रीवरदमूर्तये नमो नमः। एतत् अथर्वशीर्षं योधिते स ब्रह्म भूयाय कल्पते स सर्वतः सुखमेधते स सर्वविघ्नैर्बाध्यते स पञ्चमहापापात् प्रमुच्यते। सायं धियानो दिवसकृतं पापं नाश्यति प्रातर्धियानो रात्रिकृतं पापं नाश्यति। सायं प्रातः प्रायुङ्जानो अपापो भवति सर्वत्राधियानो विघ्नो भवति धर्मार्थकाममोक्षं च विन्दति। इदम् अथर्वशीर्षं शिष्याय न देयम् यो यदि मोहात् दास्यति स पापीयान् भवति। सहस्रावृतनात् यं यं काममधीते तव तमनेन साध्येत्। अनेन गणपति भीष्यन्ति न वाग्मी भवति। चतुर्थयामन् प्रसञ्जपति स विद्यावान् भवति स यशोवान् भवति। इत्यर्थवर्णवाक्यं ब्रह्माद्यावरणं विद्यात्
न बिभेति कदाचनेति। यो दुर्वां कुरैर्यजति स वैश्वणोपमो भवति। यो लार्जयति स यशोवान् भवति। स मेधावान् भवति। यो मोदकसहस्रेण यजति स वाञ्छितफलमवाप्नोति। यः साज्यस्मृतिर्यजति स सर्वं लभते स सर्वं लभते। अष्टो ब्राह्मणान् सम्यक् ग्रहयित्वा सूर्यवर्चस्वी भवति। सूर्यग्रहे महानद्यां प्रतिमा सन्निधो वाजपत्वा सिद्धमन्त्रो भवति। महाविघ्नात् प्रमुच्यते महादोषात् प्रमुच्यते महापापात् प्रमुच्यते। स सर्वविद्वति स सर्वविद्वति य एवं वेद इत्युपनिषद्। हरिः ओम्। नमस्ते गणपतये। त्वमेव प्रत्यक्षं तत्त्वमसि। त्वमेव केवलं कर्तासि। त्वमेव केवलं धर्तासि। त्वमेव केवलं हर्तासि। त्वमेव सर्वं खल्विदं ब्रह्मासि। त्वं साक्षादात्मसि नित्यम्। ऋतं वच्मि सत्यं वच्मि। त्वं माम् अवक्तारम् अवश्रोतारम् अवदातारम् अवधातारम् अवानुचानमवशिष्यम् अवपश्चातात् अवपुरस्तात् अवुत्तरातात् अवदक्षिणातात् अवचोर्ध्वरातात् अवधरातात् अवाधरातात् सर्वतो मां पाहि पाहि समन्तात्। त्वं वाङ्मयस्त्वं चिन्मयः त्वमानन्दमयस्त्वं ब्रह्ममयः। त्वं सच्चिदानन्दादितीयोऽसि। त्वं प्रत्यक्षं ब्रह्मासि। त्वं ज्ञानमयो विज्ञानमयोऽसि। सर्वं जगदिदं तत्त्वो जायते सर्वं जगदिदं तत्त्वस्तिष्ठति। सर्वं जगदिदं त्वयि लयमेष्यति। सर्वं जगदिदं त्वयि प्रत्येति। त्वं भूमिरापो नलो नीलो नभः। त्वं चत्वारि वाक्यपदानि। त्वं गुणत्रयातीतः त्वमस्थात्रयातीतः। त्वं देहत्रयातीतः त्वं कालत्रयातीतः। त्वं मूलाधारस्थितोऽसि नित्यम्। त्वं शक्तित्रयात्मकः। त्वां योगिनो ध्यायन्ति नित्यम्। त्वं ब्रह्मा त्वं विष्णुस्त्वं रुद्रस्त्वं इन्द्रस्त्वं अग्निस्त्वं वायुस्त्वं सूर्यस्त्वं चन्द्रमास्त्वं ब्रह्म भूर्भुवः स्वरोऽहम्। गणादिं पूर्यमुच्चार्य वर्णादिं तदन्तरम् अनुस्वारः परतरः अर्धेन्दुलसितं तारेण रिद्धम्। एतत्त्वमनुस्वरूपम् गकारः पूर्वरूपम् अकारो मध्यमरूपम् अनुस्वार चान्त्यरूपम् बिन्दुरुत्तररूपम्। नादः सन्धानं सहिता सन्धिः शेषा गणेश विद्या गणकृषिः निश्ची गायत्रीच्छन्दः गणपतिर्देवता। ॐ गं गणपते नमः। एकदन्ताय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्ती प्रचोदयात्। एकदन्तं चतुर्हस्तं पाशं कुशधारिणं रदं च वरदं हस्तैर्बिभ्राणं मूषकध्वजं रक्तं लम्बोदरं शूर्पकर्णकं रक्तवाससं रक्तगन्धानुलिप्ताङ्गं रक्तपुष्पैः सुपूजितं भक्तानुकम्पिनं देवं जगत्कारणमच्युतम् आविर्भूतं च सृष्ट्यादौ प्रकृतेः पुरुषात् परम् एवं ध्यायति यो नित्यं स योगी योगिनां वरः। नमो व्रातपतये नमो गणपतये नमः प्रथमपतये नमस्तेस्तु लम्बोदराय एकदन्ताय विघ्ननाशिने शिवसुताय श्रीवरदमूर्तये नमो नमः। एतत् अथर्वशीर्षं योधिते स ब्रह्म भूयाय कल्पते स सर्वतः सुखमेधते स सर्वविघ्नैर्बाध्यते स पञ्चमहापापात् प्रमुच्यते। सायं धियानो दिवसकृतं पापं नाश्यति प्रातर्धियानो रात्रिकृतं पापं नाश्यति। सायं प्रातः प्रायुङ्जानो अपापो भवति सर्वत्राधियानो विघ्नो भवति धर्मार्थकाममोक्षं च विन्दति। इदम् अथर्वशीर्षं शिष्याय न देयम् यो यदि मोहात् दास्यति स पापीयान् भवति। सहस्रावृतनात् यं यं काममधीते तव तमनेन साध्येत्। अनेन गणपति भीष्यन्ति न वाग्मी भवति। चतुर्थयामन् प्रसञ्जपति स विद्यावान् भवति स यशोवान् भवति। इत्यर्थवर्णवाक्यं
ब्रह्माद्यावरणं विद्यात् न बिभेति कदाचनेति। यो दुर्वां कुरैर्यजति स वैश्वणोपमो भवति। यो लार्जयति स यशोवान् भवति। स मेधावान् भवति। यो मोदकसहस्रेण यजति स वाञ्छितफलमवाप्नोति। यः साज्यस्मृतिर्यजति स सर्वं लभते स सर्वं लभते। अष्टो ब्राह्मणान् सम्यक् ग्रहयित्वा सूर्यवर्चस्वी भवति। सूर्यग्रहे महानद्यां प्रतिमा सन्निधो वाजपत्वा सिद्धमन्त्रो भवति। महाविघ्नात् प्रमुच्यते महादोषात् प्रमुच्यते महापापात् प्रमुच्यते। स सर्वविद्वति स सर्वविद्वति य एवं वेद इत्युपनिषद्। हरिः ओम्। नमस्ते गणपतये। त्वमेव प्रत्यक्षं तत्त्वमसि। त्वमेव केवलं कर्तासि। त्वमेव केवलं धर्तासि। त्वमेव केवलं हर्तासि। त्वमेव सर्वं खल्विदं ब्रह्मासि। त्वं साक्षादात्मसि नित्यम्। ऋतं वच्मि सत्यं वच्मि। त्वं माम् अवक्तारम् अवश्रोतारम् अवदातारम् अवधातारम् अवानुचानमवशिष्यम् अवपश्चातात् अवपुरस्तात् अवुत्तरातात् अवदक्षिणातात् अवचोर्ध्वरातात् अवधरातात् अवाधरातात् सर्वतो मां पाहि पाहि समन्तात्। त्वं वाङ्मयस्त्वं चिन्मयः त्वमानन्दमयस्त्वं ब्रह्ममयः। त्वं सच्चिदानन्दादितीयोऽसि। त्वं प्रत्यक्षं ब्रह्मासि। त्वं ज्ञानमयो विज्ञानमयोऽसि। सर्वं जगदिदं तत्त्वो जायते सर्वं जगदिदं तत्त्वस्तिष्ठति। सर्वं जगदिदं त्वयि लयमेष्यति। सर्वं जगदिदं त्वयि प्रत्येति। त्वं भूमिरापो नलो नीलो नभः। त्वं चत्वारि वाक्यपदानि। त्वं गुणत्रयातीतः त्वमस्थात्रयातीतः। त्वं देहत्रयातीतः त्वं कालत्रयातीतः। त्वं मूलाधारस्थितोऽसि नित्यम्। त्वं शक्तित्रयात्मकः। त्वां योगिनो ध्यायन्ति नित्यम्। त्वं ब्रह्मा त्वं विष्णुस्त्वं रुद्रस्त्वं इन्द्रस्त्वं अग्निस्त्वं वायुस्त्वं सूर्यस्त्वं चन्द्रमास्त्वं ब्रह्म भूर्भुवः स्वरोऽहम्। गणादिं पूर्यमुच्चार्य वर्णादिं तदन्तरम् अनुस्वारः परतरः अर्धेन्दुलसितं तारेण रिद्धम्। एतत्त्वमनुस्वरूपं गकारः पूर्वरूपम् अकारो मध्यमरूपम् अनुस्वारचान्त्यरूपं बिन्दुरुत्तररूपं नादः सन्धानं सहिता सन्धिः शेषा गणेश विद्या गणकृषिः निश्ची गायत्रीच्छन्दः गणपतिर्देवता। ॐ गं गणपते नमः। एकदन्ताय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्ती प्रचोदयात्। एकदन्तं चतुर्हस्तं पाशं कुशधारिणं रदं च वरदं हस्तैर्बिभ्राणं मूषकध्वजं रक्तं लम्बोदरं शूर्पकर्णकं रक्तवाससं रक्तगन्धानुलिप्ताङ्गं रक्तपुष्पैः सुपूजितं भक्तानुकम्पिनं देवं जगत्कारणमच्युतम् आविर्भूतं च सृष्ट्यादौ प्रकृतेः पुरुषात् परम् एवं ध्यायति यो नित्यं स योगी योगिनां वरः। नमो व्रातपतये नमो गणपतये नमः प्रथमपतये नमस्तेस्तु लम्बोदराय एकदन्ताय विघ्ननाशिने शिवसुताय श्रीवरदमूर्तये नमो नमः। एतत् अथर्वशीर्षं योधिते स ब्रह्म भूयाय कल्पते स सर्वतः सुखमेधते स सर्वविघ्नैर्बाध्यते स पञ्चमहापापात् प्रमुच्यते। सायं धियानो दिवसकृतं पापं नाश्यति प्रातर्धियानो रात्रिकृतं पापं नाश्यति। सायं प्रातः प्रायुङ्जानो अपापो भवति सर्वत्राधियानो विघ्नो भवति धर्मार्थकाममोक्षं च विन्दति। इदम् अथर्वशीर्षं शिष्याय न देयम् यो यदि मोहात् दास्यति स पापीयान् भवति
सहस्रावृतनाथ यम यम काममधीते तब तमनेन साध्येत अनेन गणपति भीष्यन्ति न वाग्मी भवति चतुर्थयामन प्रसञ्जपति स विद्यावान भवति स यशोवान भवति इत्यर्थवर्णवाक्यं ब्रह्माद्यावरणं विद्यात् न विभेति कदाचनेति यो दुर्वां कुरैर्यजति स वैश्वणोपमो भवति यो लार्जयति स यशोवान भवति स मेधावान भवति यो मोदकसहस्रेण यजति स वाञ्छितफलमवाप्नोति यः साज्यस्मृतिर्यजति स सर्वं लभते अष्टो ब्राह्मणान् सम्यक् ग्रहयित्वा सूर्यवर्चस्वी भवति सूर्यग्रहे महानद्यां प्रतिमा सन्निधो वाजपत्वा सिद्धमन्त्रो भवति महाविघ्नात् प्रमुच्यते महादोषात् प्रमुच्यते महापापात् प्रमुच्यते स सर्वविद्वति य एवं वेद इत्युपनिषद्। हरिः ओम्। नमस्ते गणपतये त्वमेव प्रत्यक्षं तत्त्वमसि त्वमेव केवलं कर्तासि त्वमेव केवलं धर्तासि त्वमेव केवलं हर्तासि त्वमेव सर्वं खल्विदं ब्रह्मासि त्वं साक्षादात्मसि नित्यं ऋतं वच्मि सत्यं वच्मि त्वं माम् अवक्तारम् अवश्रोतारम् अवदातारम् अवधातारम् अवानुचानमवशिष्यम् अवपश्चातात् अवपुरस्तात् अवुत्तरातात् अवदक्षिणातात् अवचोर्ध्वरातात् अवधरातात् अवाधरातात् सर्वतो मां पाहि पाहि समन्तात् त्वं वाङ्मयस्त्वं चिन्मयः त्वमानन्दमयस्त्वं ब्रह्ममयः त्वं सच्चिदानन्दादितीयोऽसि त्वं प्रत्यक्षं ब्रह्मासि त्वं ज्ञानमयो विज्ञानमयोऽसि सर्वं जगदिदं तत्त्वो जायते सर्वं जगदिदं तत्त्वस्तिष्ठति सर्वं जगदिदं त्वयि लयमेष्यति सर्वं जगदिदं त्वयि प्रत्येति त्वं भूमिरापो नलो नीलो नभः त्वं चत्वारि वाक्यपदानि त्वं गुणत्रयातीतः त्वमस्थात्रयातीतः त्वं देहत्रयातीतः त्वं कालत्रयातीतः त्वं मूलाधारस्थितोऽसि नित्यं त्वं शक्तित्रयात्मकः त्वां योगिनो ध्यायन्ति नित्यं त्वं ब्रह्मा त्वं विष्णुस्त्वं रुद्रस्त्वं इन्द्रस्त्वं अग्निस्त्वं वायुस्त्वं सूर्यस्त्वं चन्द्रमास्त्वं ब्रह्म भूर्भुवः स्वरोऽहं गणादिं पूर्यमुच्चार्य वर्णादिं तदन्तरम् अनुस्वारः परतरः अर्धेन्दुलसितं तारेण रिद्धम् एतत्त्वमनुस्वरूपं गकारः पूर्वरूपम् अकारो मध्यमरूपम् अनुस्वारचान्त्यरूपम् बिन्दुरुत्तररूपम् नादः सन्धानं सहिता सन्धिः शेषा गणेश विद्या गणकृषिः निश्ची गायत्रीच्छन्दः गणपतिर्देवता ॐ गं गणपते नमः एकदन्ताय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्ती प्रचोदयात् एकदन्तं चतुर्हस्तं पाशं कुशधारिणं रदं च वरदं हस्तैर् बिभ्राणं मूषकध्वजं रक्तं लम्बोदरं शूर्पकर्णकं रक्तवाससं रक्तगन्धानुलिप्ताङ्गं रक्तपुष्पैः सुपूजितं भक्तानुकम्पिनं देवं जगत्कारणमच्युतम् आविर्भूतं च सृष्ट्यादौ प्रकृतेः पुरुषात् परम् एवं ध्यायति यो नित्यं स योगी योगिनां वरः। नमो व्रातपतये नमो गणपतये नमः प्रथमपतये नमस्तेस्तु लम्बोदराय एकदन्ताय विघ्ननाशिने शिवसुताय श्रीवरदमूर्तये नमो नमः। एतत् अथर्वशीर्षं योधिते स ब्रह्म भूयाय कल्पते स सर्वतः सुखमेधते स सर्वविघ्नैर्बाध्यते स पञ्चमहापापात् प्रमुच्यते सायं धियानो दिवसकृतं पापं नाश्यति प्रातर्धियानो रात्रिकृतं पापं नाश्यति सायं प्रातः प्रायुङ्जानो अपापो भवति सर्वत्राधियानो विघ्नो भवति धर्मार्थकाममोक्षं च विन्द्यति इदम् अथर्वशीर्षं शिष्याय न देयम्
यो यदि मोहात् दास्यति स पापीयान् भवति सहस्रावृतनात् यं यं काममधीते तव तमनेन साध्येत् अनेन गणपति भीष्यन्ति न वाग्मी भवति चतुर्थयामन् प्रसञ्जपति स विद्यावान् भवति स यशोवान् भवति इत्यर्थवर्णवाक्यं ब्रह्माद्यावरणं विद्यात् न विभेति कदाचनेति यो दुर्वां कुरैर्यजति स वैश्वणोपमो भवति यो लार्जयति स यशोवान् भवति स मेधावान् भवति यो मोदकसहस्रेण यजति स वाञ्छितफलमवाप्नोति यः साज्यस्मृतिर्यजति स सर्वं लभते स सर्वं लभते अष्टो ब्राह्मणान् सम्यक् ग्रहयित्वा सूर्यवर्चस्वी भवति सूर्यग्रहे महानद्यां प्रतिमा सन्निधो वाजपत्वा सिद्धमन्त्रो भवति महाविघ्नात् प्रमुच्यते महादोषात् प्रमुच्यते महापापात् प्रमुच्यते स सर्वविद्वति स सर्वविद्वति य एवं वेद इत्युपनिषद्। हरिः ओम् नमस्ते गणपतये त्वमेव प्रत्यक्षं तत्त्वमसि त्वमेव केवलं कर्तासि त्वमेव केवलं धर्तासि त्वमेव केवलं हर्तासि त्वमेव सर्वं खल्विदं ब्रह्मासि त्वं साक्षादात्मसि नित्यम् ऋतं वच्मि सत्यं वच्मि औ त्वं माम् अवक्तारम् अवश्रोतारम् अवदातारम् अवधातारम् अवानुचानमवशिष्यम् औ पश्चातात् औ पुरस्तात् अवुत्तरातात् औ दक्षिणातात् औ चोर्ध्वरातात् औ धरातात् अवाधरातात् सर्वतो मां पाहि पाहि समन्तात् त्वं वाङ्मयस्त्वं चिन्मयः त्वमानन्दमयस्त्वं ब्रह्ममयः त्वं सच्चिदानन्दादितीयोऽसि त्वं प्रत्यक्षं ब्रह्मासि त्वं ज्ञानमयो विज्ञानमयोऽसि सर्वं जगदिदं तत्त्वो जायते सर्वं जगदिदं तत्त्वस्तिष्ठति सर्वं जगदिदं त्वयि लयमेष्यति सर्वं जगदिदं त्वयि प्रत्येति त्वं भूमिरापो नलो नीलो नभः त्वं चत्वारि वाक्यपदानि त्वं गुणत्रयातीतः त्वमस्थात्रयातीतः त्वं देहत्रयातीतः त्वं कालत्रयातीतः त्वं मूलाधारस्थितोऽसि नित्यं त्वं शक्तित्रयात्मकः त्वां योगिनो ध्यायन्ति नित्यं त्वं ब्रह्मा त्वं विष्णुस्त्वं रुद्रस्त्वं इन्द्रस्त्वं अग्निस्त्वं वायुस्त्वं सूर्यस्त्वं चन्द्रमास्त्वं ब्रह्म भूर्भुवः स्वरोऽहं गणादिं पूर्यमुच्चार्य वर्णादिं तदन्तरम् अनुस्वारः परतरः अर्धेन्दुलसितं तारेण रिद्धम् एतत्त्वमनुस्वरूपं गकारः पूर्वरूपम् अकारो मध्यमरूपम् अनुस्वारचान्त्यरूपं बिन्दुरुत्तररूपं नादः सन्धानं सहिता सन्धिः शेषा गणेशविद्या गणकृषिः निश्ची गायत्रीच्छन्दः गणपतिर्देवता ॐ गं गणपते नमः एकदन्ताय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्ती प्रचोदयात् एकदन्तं चतुर्हस्तं पाशं कुशधारिणं रदं च वरदं हस्तैर्बिभ्राणं मूषकध्वजं रक्तं लम्बोदरं शूर्पकर्णकं रक्तवाससं रक्तगन्धानुलिप्ताङ्गं रक्तपुष्पैः सुपूजितं भक्तानुकम्पिनं देवं जगत्कारणमच्युतम् आविर्भूतं च सृष्ट्यादौ प्रकृतेः पुरुषात् परम् एवं ध्यायति यो नित्यं स योगी योगिनां वरः। नमो व्रातपतये नमो गणपतये नमः प्रथमपतये नमस्तेस्तु लम्बोदराय एकदन्ताय विघ्ननाशिने शिवसुताय श्रीवरदमूर्तये नमो नमः। एतत् अथर्वशीर्षं योधिते स ब्रह्म भूयाय कल्पते स सर्वतः सुखमेधते स सर्वविघ्नैर्बाध्यते स पञ्चमहापापात् प्रमुच्यते सायं धियानो दिवसकृतं पापं नाश्यति
प्रातर्धियानो रात्रिकृतं पापं नाश्यति सायं प्रातः प्रायुङ्जानो अपापो भवति सर्वत्राधियानो विघ्नो भवति धर्मार्थकाममोक्षं च विन्द्यति इदम् अथर्वशीर्षं शिष्याय न देयम् यो यदि मोहात् दास्यति स पापीयान् भवति सहस्रावृतनात् यं यं काममधीते तव तमनेन साध्येत् अनेन गणपति भीष्यन्ति न वाग्मी भवति चतुर्थयामन् प्रसञ्जपति स विद्यावान् भवति स यशोवान् भवति इत्यर्थवर्णवाक्यं ब्रह्माद्यावरणं विद्यात् न बिभेति कदाचनेति यो दुर्वां कुरैर्यजति स वैश्वणोपमो भवति यो लार्जयति स यशोवान् भवति स मेधावान् भवति यो मोदकसहस्रेण यजति स वाञ्छितफलमवाप्नोति यः साजिस्मृतिर्यजति स सर्वं लभते अष्टो ब्राह्मणान् सम्यक् ग्रहयित्वा सूर्यवर्चस्वी भवति सूर्यग्रहे महानद्यां प्रतिमा सन्निधो वाजपत्वा सिद्धमन्त्रो भवति महाविघ्नात् प्रमुच्यते महादोषात् प्रमुच्यते महापापात् प्रमुच्यते स सर्वविद्वति य एवं वेद इत्युपनिषद्। ओम शान्तिः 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 इति गणपत्यथर्वशीर्षं सम्पूर्णम्।